अत्र अयं कार्यक्रमः श्री शंकर शिक्षायतन वैदिक शोध संस्थान इत्यनया संस्थया समायोजितः वर्तते। राष्ट्रीय संगोष्ठी इयं वर्तते। अत्र च विषयरूपेण गीता विज्ञान भाष्य, गीता शास्त्र रहस्य विमर्श इति इत्यनयोः ग्रंथद्वयोः प्रतिपाद्यं यद् वर्तते तदेव अत्र विषयरूपेण समुपस्थितो वर्तते। मान्याः, इदानीं न पूर्वतः एव वयं शृणुमः, जानीमः यत् अस्याः संस्थायाः ये खलु संस्थापकाः आसन् पंडितप्रवराः मधुसूदन ओझा महाभागाः, ते वस्तुतः वैदिक सनातनस्य एक गौरवभूताः ते आसन्। एतदपि वक्तुं शक्नुमः, अत्र अतिशयोक्तिः नास्ति यत् ते अवताररूपेणैव अस्माकं समक्षम्, अस्माकं कृते भारतीय संस्कृतेः संरक्षणाय ते समागताः, स्वकीयं कार्यं प्रतिपादितवन्तः। सर्वादौ अहम् एकेन पद्येन महोदयानां स्वागतं, महोदयानां श्री ओझा महाभागानां पादपद्मयोः एकेन पद्येन पुष्पांजलिं विनिवेदयामि। प्रस्थानत्रय भाष्य भाषितमणि सो वेद तत्वागमी। प्रस्थानत्रय भाष्य भाषितमणि सो वेद तत्वागमी। शास्त्रद्वंद्व घनांधकार निधने, शास्त्रद्वंद्व घनांधकार निधने संदीप्त दीन प्रणीः। दीन प्रणीः इत्युक्ते सूर्यः। संदीप्त दीन प्रणीः वेदार्थ प्रतिपादनेति कुशलो विज्ञान दृष्ट्यग्रणीः। यतो हि विज्ञान वैज्ञानिक दृष्ट्या प्राथम्येन यत् वैदिक मंत्राणां विवेचनम् अभूत् तत् श्रीमतां कर कमलयोः एव अभूत्। एतदर्थं तत्र वर्तते विज्ञान दृष्ट्यग्रणीः ओझा श्री मधुसूदनो बुधवरस्तद्विश्ववन्द्यं नुमः। ओझा श्री मधुसूदनो बुधवरस्तद्विश्ववन्द्यं नुमः। एतद् अस्माकं पुष्पांजलिः वर्तते श्रीमताम् ओझा महाभागानां चरणकमलयोः। अग्रे वस्तुतः श्रीमतां योगदानं न केवलं गीतायाम् एव, अपितु अस्माभिः यदधीतं यश्रुतं यत् प्रस्थानत्रयी यद्वर्तते, अतएव तत्र पद्य पुष्पांजल्याम् अस्माभिः प्रस्थानत्रय इति योजितं। यतो हि तेषां लेखने यत् प्रस्थानत्रयी वर्तते, या प्रस्थानत्रयी वर्तते, त्रिषु विशिष्ट ग्रंथेषु तेषां लेखनी तत्र निरस्र अजस्र धारा रूपेण प्रवाहिता आसीत्। उपनिषदि तेषां महाभागानाम् उपनिषद हृदयम् इति उपनिषद हृदय इति कृत्वा तेषाम् उपनिषदि व्याख्यानम् आसीत्। तथैव ब्रह्मसूत्रे शारीरक विज्ञान भाष्यम् इति कृत्वा
महाभागानाम् अथ च गीता विषये एतद् विज्ञानभाष्यम् इति महाभागानां योगदानं वर्तते। अथ च श्रीमतां ये प्रधान खलु शिष्याः आसन् ते गीता ते मोतीलाल शास्त्री महाभागाः तेपि हिंदी तस्य यत् संस्कृत भाषायां महाभागानां यत् लेखनम् आसीत् तस्य हिंदी भाषायां ते अनुवादं कृतवन्तः। श्रीमन्तः महाभागानां शिष्याः मोतीलाल शास्त्री महाभागाः। अस्तु एतत् सर्वं श्रीमतां यतोहि तत्र श्री रामचरितमानसे उच्यते जाने बिनु परतीति न होई बिनु परतीति प्रीति नहीं होई। तो एतदर्थं पूर्वं श्रीमतां यद् वैशिष्ट्यं तत्तु अवश्यमेव ज्ञेयं भवति, आदौ अवश्यमेव ज्ञेयं भवति। एतदर्थम् अस्माभिः आदौ श्रीमतां वैशिष्ट्यं किञ्चित् प्रतिपादितम्। अस्तु अग्रे यदि गीता विषये चिन्तयामः, प्रस्थानत्रयी यद्वर्तते तासु प्रस्थानत्रयीषु गीता मुख्या वर्तते इति सर्वैः अंगीक्रियते, सर्वैः परिष्क्रियते, प्रशंस्यते च। नूनं गीता मुख्या वर्तते। किमर्थं? यतोहि एतदर्थं मुख्या नास्ति यत् तस्य बहु बृहत् कायः तस्याः बहु बृहत् कायः वर्तते इति कृत्वा गीतायां प्रामुख्यं नास्ति, गीतायां वैशिष्ट्यं नास्ति, अपितु 700 श्लोकानां यः संग्रहः गीतारूपेण वर्तते तत्र सर्वेपि श्लोकाः अतीव महत्वपूर्णाः वर्तन्ते। उदाहरणरूपेण वयम् अङ्गीकुर्मः। श्रीमद्भगवद्गीतायाः एका एव फक्किका पंक्तिः सम्पूर्णम् एकं तत्र आस्तिक दर्शनस्य आधारभूतं भवति। ना सतो विद्यते भावो ना भावो विद्यते सतः। एकमेव एका एव पंक्तिः वर्तते। ना सतो विद्यते भावो ना भावो विद्यते सतः। पंक्तिम् इमाम् अधिकृत्य संपूर्णं सांख्यशास्त्रं सांख्यदर्शनं प्रवर्तते। एतादृशं वैशिष्ट्यं गीतायाः वर्तते। अथ च गीतायां मुख्यरूपेण अस्माकम् अग्रजाः अतीव विद्वांसः सरलाः मयि बहु स्नेह्यन्ति। एतादृशाः अस्माकम् अग्रजाः आशुतोष महाभागाः इदानीमेव सर्वं प्रतिपादितवन्तः गीतायाः वैशिष्ट्यं। वस्तुतः किञ्चित् अहमपि तत्र वक्तुम् इच्छामि। गीतायाः वैशिष्ट्यं यद्वर्तते तद्वैशिष्ट्ये प्रथमं तु मुख्यत्वेन कर्मयोगस्य ज्ञानयोगस्य च अथ च तृतीयं भक्तियोगस्य मुख्यत्वेन उपदेशः वर्तते। प्रथमं कर्मयोगः। कर्मयोगी और ज्ञानयोग इत्युक्ते सांख्ययोग। यद्यपि अग्रे गत्वा स्वयमेव भगवान् वदति सांख्ययोगो पृथक्बालाः प्रवदन्ति न पंडिताः इति। क्लेशः नास्ति न? संस्कृत भाषया यदि
संस्कृत भाषया कुर्मश्चेत् अत्र नापि कापि बाधा। ओ अस्तु। तो तत्र प्रथमं कर्मयोगः। तो कर्मयोगे सः संपूर्णं कर्म विषये यद् वैशिष्ट्यं वर्तते, कर्मणः यत् स्वरूपं वर्तते, एतत् सर्वम् अंगीकृत्य भगवता प्रतिपादितम्। अत्यंत मुख्यत्वेन इयं पंक्तिः तत्र आगच्छति, कर्मण्येवाधिकारस्ते मा फलेषु कदाचन। अर्थात कर्मण्येव अधिकारः, फलेषु अधिकारः नास्ति। अत्र तात्पर्यं किं वर्तते? तात्पर्यम् इदं वर्तते, यदि फलाकांक्षी भूत्वा कश्चन पुरुषः किमपि कर्म करोति, नूनं स्वकीयं लक्ष्यं नैव स्वकीयं लक्ष्यं प्राप्नुयात् इति नैव वक्तुं शक्नुमः। किमर्थं? कदाचित् यदि तस्य कर्म निष्फलं भवति चेत् सः उदासीनो भूत्वा तत्रैव स्थितो भूत्वा अग्रे कार्यं नैव सम्पादयिष्यति। परन्तु यदि फलानाकांक्षी भूत्वा फलानाकांक्षी भूत्वा यदि स्वकीयं कर्म करोति चेत् नूनं कदापि विफलत्वं साफल्याभावं नैव प्राप्तुं शक्नोति। तो एतदर्थं साफल्या भावो न स्यात्, भावः न भवेत्। एतदर्थं कर्मण्येवाधिकारस्ते मा फलेषु कदाचन इति पंक्तिः अवश्यमेव स्वकीय जीवने अंगीकर्तव्या, ताम अधिकृत्य स्वकीयं जीवन यापनं कर्तव्यमिति। अस्तु, अग्रे ज्ञान विषये, यद्यपि ज्ञान विषये कथयति तत्र कर्म ज्ञान इत्यनयोर्मध्ये ज्ञान श्रेष्ठः, तयोर्मध्ये यद् ज्ञानं वर्तते तत् श्रेयः वर्तते। परन्तु अग्रे गत्वा स्वयमेव कथयति उभयोर्मध्ये कश्चन तत्र विशिष्टः भेदः नास्ति, सूक्ष्मभेदः वर्तते इति कृत्वा अग्रे गच्छति। पुनः तत्र भक्ति इत्यस्य 12 भक्ति इत्यस्य विवेचनं करोति। ततः पूर्वं विश्वदर्शनस्य, तो अत्रापि किमपि वैशिष्ट्यं वर्तते। 12 भक्ति विषयकं ज्ञानं भगवान् करोति। ततः पूर्वं 11 विश्वदर्शनं कारयति, स्वकीयं स्वरूपं दर्शयति। किमर्थं? यावत् कस्यचित् पुरुषस्य वैशिष्ट्यं वयं न जानीमः, तावत् तस्य पुरुषस्य विषये मदीया निष्ठा नैव भवितुम् अर्हति। मदीया निष्ठा कदा भवति? मदीया निष्ठा तदा संपादिता भवति, तदा मदीया निष्ठा शाश्वत रूपेण भवति, यदा यस्य पुरुषस्य विषये अहं तत्र श्रद्धा रूपेण पश्यामि, तस्य वैशिष्ट्यं यदि अहं जानामि चेत् तस्य विषये श्रद्धा भवति। अतएव 11 भगवान् स्वकीयं वैशिष्ट्यं दर्शयति। अर्जुन पश्य, संपूर्णं जगत् मयि वर्तते, अहमेव जगद्रूपेण
जगद्रूपेण अहमेव आगच्छामि अहमेव भवामि तत्सृष्ट्वा तदनुप्राविशत् सः किं करोति लूता तंतुवत् इत्यादिकं तस्य उदाहरणं वर्तते। तस्यैव वेदांत शास्त्रम् अभिन्न निमित्तोपादान कारणम् इति वदति। तत्र निमित्त कारणं भिन्नं नास्ति, उपादान कारणं भिन्नं नास्ति, अपितु अभिन्न निमित्तोपादान कारणं स्वयमेव ईश्वरः भवति इति। तो अस्तु सर्वं तत् दर्शयति और तत्र ईश्वरः भगवान् कृष्णः सर्वं दर्शयति अर्जुनम्। अतएव कथयति सर्वोपनिषदः गावः सर्वोपनिषदो गावः दुग्धा गोपालनन्दनः वत्सः तत्र पार्थः वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। एतेन प्रकारेण तत्र इदमेव यतो हि यावत्पर्यन्तं कश्चन एतादृशं तत्र वैशिष्ट्ययुक्तं पात्रं न भविष्यति यत्र दुग्धस्य स्थापनं भवेत्। पात्रं स्वच्छं पवित्रं भविष्यति चेत् तत्र किमपि विशिष्टं शुद्धं वस्तु स्थापयितुं शक्यते। अतएव तत्र गीतारूपं यत् अमृतं वर्तते तस्य अमृतस्य लाभः कदा भविष्यति तदा कथयति यदा पार्थः वत्सरूपेण भविष्यति तदनन्तरं तद्दुग्धम् आगमिष्यति अन्येपि सुधयः भोक्तारः भविष्यन्ति इति। अस्तु इदानीम् एतत् सर्वं यद्यपि एतत् सर्वं ओझा श्री तत्र प्रातः स्मरणीयेन ओझा महाभागेन संपूर्णम् एतदेव उक्तं, परन्तु स्वकीय दृष्ट्या वैज्ञानिक दृष्ट्या वैशिष्ट्यं सम्पाद्य तत्र स्वकीयम् एकं विशिष्टं चिन्तनं प्रक्षिप्य ते एतत् प्रतिपादयन्ति। अतएव तेषां व्याख्यानं यद् वर्तते तद् वैशिष्ट्यं धारयति। तेषाम् एतत् अस्माकं लक्ष्य गीता इति कृत्वा यद् वर्तते यः भागः वर्तते स एव विषयरूपेण मत्कृते सुनिश्चितः वर्तते। अतएव तत्र अस्माभिः यद् दृष्टं लक्ष्य गीता इति पंचमः प्रकाशः वर्तते। तत्र कथयति अथातो लक्ष्य गीतास्यां गीतायां विनिगूहिता गीता रहस्यमेतस्यां लक्ष्यते परिशीलनात् इति श्रीमतां संभवतः श्रीमतामेव अयं श्लोकः, यतो हि गीतायाः तु नास्ति, श्रीमतामेव श्लोकः। तत्र तदनन्तरं विभागरूपेण यत् श्रीमतां विभागः वर्तते, यथा अत्र सामान्यरूपेण गीतायां वयं यत् पश्यामः तत्र येन रूपेण विभागं पश्यामः तत्तु कर्म योगः, ज्ञान योगः, सांख्य योगः तदेव ज्ञान योगः, भक्ति योगः। परन्तु अत्र किमपि वैशिष्ट्यं श्रीमद्भिः प्रतिपादितं तद्वर्तते भक्ति योगः पूर्वं, तदनन्तरं कर्म योगः, ज्ञान योगः, बुद्धि योगः। तत्र श्लोकानामपि कदाचित् कुत्रापि उल्लेखः वर्तते यद् भक्ति योगे भक्ति योग विषयक तत्र 20 श्लोकाः वर्तन्ते, तथैव कर्म योग विषयक 9 श्लोकाः वर्तन्ते, ज्ञान योग विषयक 29 श्लोकाः, तथैव 27 श्लोकाः बुद्धि योग रूपेण वर्तन्ते। तत् सर्वम् अथ च यत् अस्माभिः दृष्टं, यद्यपि एतत् सर्वं बृहद् रूपेण
अस्माभिः संकलितं, परन्तु इदानीं किं वर्तते, इदानीं गृहे आगतोऽस्मि, अतएव तस्य संकलनस्य अत्र मदीय पार्श्वे तस्य संग्रहः नास्ति, अतएव अहं कदाचित् तत्तु प्रेषयिष्यामि, परन्तु यत् सूक्ष्म वर्तते, सूक्ष्मं यत् किमपि बिन्दुरूपेण वर्तते तत् कदाचित् अस्माकं पार्श्वे वर्तते, तदेव नीत्वा वदामि। तो तत्र ते महाभागाः वदन्ति वस्तुतः भक्ति संपादनाय एव एतत् सर्वं वर्तते। यत् किमपि अन्यद् वर्तते तत्सर्वं भक्ति संपादनाय, भक्ति योग संपादनाय वर्तते। यथा वयं क्षेत्रे यदि क्षेत्रात् किं व्रीहिम् इच्छामः चेत् तदर्थम् अनेकानि कार्याणि कर्तव्यानि भवन्ति, तत्सर्वाणि कार्याणि व्रीहि प्राप्त्यर्थं भवन्ति। तो तत् तेषां यथा वर्तते क्षेत्रकर्षणं, जलदानं, बीजवपनम्, एतत् सर्वं यद् वर्तते तत्तु आनुषंगिकत्वेन वर्तते, मुख्यं वर्तते व्रीहीणां प्राप्तिः स्यात्। तो तथैव अत्रापि कर्मयोगः, ज्ञानयोगः इत्यादिकं यत् किमपि वर्तते तद् भक्ति योग संपादनं भवेत्, एतदर्थं वर्तते इति श्रीमतां दृष्टिः।